भगवते वासुदेवाय। कृष्णं नारायणं वन्दे, कृष्णं वन्दे व्रजप्रियं, कृष्णं द्वैपायनं वन्दे, कृष्णं वन्दे पृथासुतम्। नमो नमः। श्रीमद्भागवत महापुराणस्य अध्ययनार्थम् अस्मिन् उपक्रमे भवतां हार्दं स्वागतम्। गतपाठे वयं त्रयोविंशं चतुर्विंशं च श्लोकं पठितवन्तः। अस्मिन् पाठे पञ्चविंशं षड्विंशं च श्लोकं पठिष्यामः। सनकादयः ऋषयः सत्सङ्गार्थं समायाताः। एकदा हि विशालायां चत्वार ऋषयो मलाः, सत्सङ्गार्थं समायाता ददृशुस्तत्र नारदम्। पदच्छेदः। एकदा हि विशालायां चत्वारः ऋषयः अमलाः सत्सङ्गार्थं समायाताः ददृशुः तत्र नारदम्। पदपरिचयः भावार्थः च। एकदा इति अव्ययम्, एकस्मिन् समये इति भावः। विशालायाम् इति आकारान्त स्त्रीलिङ्गस्य विशाला इति शब्दस्य सप्तमी विभक्तेः एकवचनान्तं रूपं विशालानगर्याम् इति भावः। चत्वारः इति रेफान्तपुंलिङ्गस्य चतुर् इति शब्दस्य प्रथमा विभक्तेः बहुवचनान्तं रूपं चतुःसङ्ख्याकाः इति भावः। ऋषयः इति इकारान्तपुंलिङ्गस्य ऋषि इति शब्दस्य प्रथमा विभक्तेः बहुवचनान्तं रूपं सनकादयः ऋषयः इति भावः। अमलाः इति अकारान्तपुंलिङ्गस्य अमल इति शब्दस्य प्रथमा विभक्तेः बहुवचनान्तं रूपं निर्मलाः इति भावः। सत्सङ्गार्थम् इति अकारान्त नपुंसकलिङ्गस्य सत्सङ्गार्थ इति शब्दस्य द्वितीया विभक्तेः एकवचनान्तं रूपं सत्सङ्गं कर्तुम् इति भावः। समायाताः इति अकारान्तपुंलिङ्गस्य समायात इति शब्दस्य प्रथमा विभक्तेः बहुवचनान्तं रूपं समागताः इति भावः। ददृशुः इति दृशिर्प्रेक्षणे इति परस्मैपदिनः धातोः कर्तरि लिट्लकारस्य प्रथमपुरुषस्य बहुवचनान्तं रूपं दृष्टवन्तः इति भावः। तत्र इति अव्ययम्, तस्यां नगर्याम् इति भावः। नारदम् इति अकारान्तपुंलिङ्गस्य नारद इति शब्दस्य द्वितीया विभक्तेः एकवचनान्तं रूपं देवर्षिं नारदम् इति भावः। अन्वयः। एकदा हि सत्सङ्गार्थं
चत्वारः अमलाः ऋषयः विशालायां समायाताः तत्र ते नारदं ददृशुः। भावार्थः: एकदा सत्सङ्गं कर्तुं ते सनकादयः चत्वारः निर्मलाः ऋषयः विशालानगर्याम् आगताः। तत्र ते नारदमहर्षिं दृष्टवन्तः। भावार्थ: एक बार सत्संग करने के लिए वे सनकादिक चारों निर्मल ऋषि विशाला नगरी में आए। वहाँ उन लोगों ने नारद जी को देखा। कुमारा ऊचुः अर्थात सनकादयः ऋषयः उक्तवन्तः। कथं ब्रह्मन् दीनमुखः कुतश्चिन्तातुरो भवान् त्वरितं गम्यते कुत्र कुतश्चागमनं तव। पदच्छेदः: कथं ब्रह्मन् दीनमुखः कुतः चिन्तातुरः भवान् त्वरितं गम्यते कुत्र कुतः च आगमनं तव। पदपरिचयः भावार्थः च। कथम् इति अव्ययं केन कारणेन इति भावः। ब्रह्मन् इति नकारान्त पुंलिङ्गस्य ब्रह्मन् इति शब्दस्य संबोधन प्रथमा विभक्तेः एकवचनान्तं रूपं हे ब्रह्मर्षे इति भावः। दीनमुखः इति अकारान्त पुंलिङ्गस्य दीनमुख इति शब्दस्य प्रथमा विभक्तेः एकवचनान्तं रूपं दुःखितमनस्कः इति भावः। कुतः इति अव्ययं कस्मात् कारणात् इति भावः। चिन्तातुरः इति अकारान्त पुंलिङ्गस्य चिन्तातुर इति शब्दस्य प्रथमा विभक्तेः एकवचनान्तं रूपं चिन्तया व्याकुलः इति भावः। भवान् इति सर्वनाम्नः तकारान्त पुंलिङ्गस्य भवत् इति शब्दस्य प्रथमा विभक्तेः एकवचनान्तं रूपं भवान् देवर्षिः नारदः इति भावः। त्वरितम् इति अकारान्त नपुंसकलिङ्गस्य त्वरित इति शब्दस्य द्वितीया विभक्तेः एकवचनान्तं रूपं शीघ्रम् इति भावः। गम्यते इति गम्लृगतौ इति आत्मनेपदिनः धातोः कर्मणि लट्लकारस्य प्रथमपुरुषस्य एकवचनान्तं रूपं प्रयाणं क्रियते इति भावः। कुत्र इति अव्ययं कस्मिन् स्थाने इति भावः। आगमनम् इति अकारान्त नपुंसकलिङ्गस्य आगमन इति शब्दस्य प्रथमा विभक्तेः एकवचनान्तं रूपं आगच्छति इति भावः। तव इति सर्वनाम्नः दकारान्त पुंलिङ्गस्य युष्मद् इति शब्दस्य षष्ठी विभक्तेः एकवचनान्तं रूपं भवतः देवर्षेः नारदस्य इति भावः। अन्वयः: ब्रह्मन् दीनमुखः कथम्? भवान् चिन्तातुरः कुतः?
कुत्र त्वरितं गम्यते तव आगमनं च कुतः। भावार्थः, हे ब्रह्मर्षि, भवतः मुखं दीनं किमर्थमस्ति? भवान् चिन्तया व्याकुलः किमर्थम् अस्ति? भवान् अत्यन्तं त्वरया कुत्र गच्छति? एवञ्च भवतः आगमनं कुतः भवति? भावार्थ, हे ब्रह्मर्षि, आपका मुख उदास क्यों है? आप चिंता से व्याकुल क्यों हैं? आप शीघ्रतापूर्वक कहाँ जा रहे हैं और आपका आगमन कहाँ से हो रहा है? अस्मिन् पाठे वयं 25, 26 च श्लोकं पठितवन्तः। अग्रिमे पाठे 27, 28 च श्लोकं पठिष्यामः। इयं भगवतः श्रीहरेः वाङ्मयी मूर्तिः, अतः अस्याः पूजा अपि वाङ्मयी एव भवेत् इति हेतोः अयम् उपक्रमः संकल्पितः वर्तते। भगवतः अस्यां वाङ्मयपूजायां सर्वेऽपि हरिभक्ताः संलग्नाः भवेयुः। शान्तिमन्त्रं वदामः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः।